शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां
मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं
शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम् शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम् शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नादित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्रामक्षमालां च पुस्तकं सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भेरुण्डां प्रणमाम्यहम्